स्वागतम शुभ स्वागतम सर्वेभ्यः छात्रेभ्यः प्रिय छात्राः वयम् अद्य दशम्यां कक्षायां पुनरावृत्तिं संपादयामः। तत्र प्रथमः पाठः अस्ति शुचि पर्यावरणम् इति पाठस्य अद्य वयं पुनरावृत्तिं संपादयामः। दुर्वहमत्र जीवितं जातं प्रकृतिरेव शरणं शुचि पर्यावरणं महानगरमध्ये चलदनिशं कालायस चक्रम मनशोषयत तनुपेशयत भ्रमति सदा वक्रम दुर्दांतैर दशनैरमुना स्यान्नैव जनग्रसनम शुचि पर्यावरणम शुचि पर्यावरणम। एतस्मिन् पद्यांशे इदानीं वयं संधिं समासान प्रत्ययान वाच्यम इत्यादिकं सर्वं पश्यामः। प्रथमं तावत् संधिं पश्यामः। रवितेजः प्रकृतिरेव संधिच्छेदं करोतु। प्रकृतिः अधिकम् एव। प्रकृतिः अधिकम् एव, समीचीनं। अभिमन्युः चलदनिशं संधिच्छेदं संपादयतु। चलत् अधिकम् अनिश। पुनः चलत अधिकम अनिशम सर। चलत अधिकम अनिशम, समीचीनम्। आदर्श कालायस चक्रम संधिच्छेदम करोतु। कालायस चक्रम सर। कालाय अधिकम सवर्ण दीर्घ संधि ही अस्ति अत्र। सवर्ण दीर्घ संधि अधिकम समीचीन। काल अधिकम अयसह चक्रम कालायस चक्रम, समीचीन। निखिल दुर्दांतैर दशनैरमुना संधिच्छेदम संपादयतु। निखिल नास्ति। निखिलः साईश्वर सर। दुर्दांतैर दशनैरमुना संधिच्छेदः कथं भवति सर? दुर्दांतैर दशनैरमुना सर। पुनः दुर्दांतैः अधिकं दशनैः अधिकं रमुना अमुना अमुना दशनैः अधिकं अमुना दुर्दांतैः दशरैः रमुना, समीचीनं। साईश्वर स्यान्नैव संधिच्छेदं संपादयतु। स्यान् अधिकं एव। ओ अशुद्धं। श्रीतन वेरी गुड। अमर स्यात् अधिकं नैव। नैव इत्यत्र कथं संधिः अमर संघ? नैव स्यात् अधिकं नैव स्यान् नैव। नैव इत्यत्र न अधिकं एव नैव। समीचीनं समीचीनं। रोहित दुर्वहम इत्यस्य विलोम पदं किम्? दुर्वहम। यस सर। हां व्हाट इज द ऑपोजिट विलोम शब्दम? दुर्वहम तन्मय कम। दुर्वहम इत्यस्य विलोम पदम्। सर सुलभम सर। सुलभम सुलभम सुवहम इति समीचीनम्। नेक्स्ट कः अस्ति? श्रीतन महानगर मध्ये इत्यत्र कथं समास विग्रहः?
महानगरस्य मध्ये समीचीनम् उत्तमम् नेक्स्ट समास फॉर साई ईश्वर कालायस चक्रम अत्र समास विग्रह कथम कालायस चक्रम समास विग्रह कालायस चक्रम तस्य विग्रह वाक्यं कथम षष्ठी तत्पुरुष समासः कोऽपि अस्ति वा कः वदति कालायस चक्रम स्पष्टं नास्ति कालायसः अयसः काल अयसः चक्रम कालायस चक्रम षष्ठी तत्पुरुष समास नेक्स्ट निखिल जनग्रसनम इत्यत्र विग्रह वाक्यं कथम जनग्रसनम समीचीनम हाँ तन्मय जातम इत्यत्र कः प्रत्ययः जातम तवतु इज पठितवान लिखितवान हसितवान तवतु प्रत्यय कम्स ओनली इन एक्टिव वॉइस नाउ जातम इज इन पैसिव वॉइस त्वं सर आई थिंक इट इज आउट ऑफ योर सिलेबस ज अधिकम त प्रत्ययः जातम पठितम लिखितम दिस इज इन द पैसिव वॉइस ओके नेक्स्ट शोषयत इत्यत्र कः प्रत्ययः साईश्वर शोषयत इत्यत्र कः प्रत्ययः शोषणं करोति इति प्रत्ययः प्रकृति प्रत्ययः व्हाट इज प्रत्यय माय डियर न जानाति रवितेज कः प्रत्ययः तवत् शोषयत् एनीबडी सर मतु प्रत्ययः बलवान् गुणवान् धनवान् मतु प्रत्ययः अत्र किमस्ति शत्रुप्रत्ययः पुल्लिङ्गे पठन् पठन्तौ पठन्तः इति भवति स्त्रीलिङ्गे पठन्ति पठन्त्यौ पठन्त्यः इति भवति नपुंसकलिङ्गे पठत् पठति पठन्ति इति भवति अत्र शोषयत् मनः शोषयत् तनुः पेषयत् सदा वक्रं चलति इति किं चक्रम् इत्यस्य शोषयत् चक्रं पेषयत् चक्रम् इति अस्ति शत्रुप्रत्ययः अस्ति शोषयत् इत्यत्रापि पेषयत् इत्यत्रापि अस्तु इदानीं सन्धयः समासाः प्रत्ययाः समाप्ताः अनन्तरं किमस्ति वाच्यं
अव्ययानि सन्ति अस्तु अनिशम इत्यस्य अर्थः कः आदर्श अनिशम शब्दार्थः कः अनिशम इत्यस्य अनिशम इत्यस्य शब्दार्थः कः दिनः सः रात्रि अनिशम दिनाच रात्रि समास विग्रहः नास्ति शब्दार्थः व्हाट इज द मीनिंग ऑफ दिस वर्ड कंटीन्यूअसली सर हां संस्कृते अनिशम अनिशम अहर्निशम इति वा अनिशम इत्यस्य अर्थः निरन्तरं सदा सर्वदा इति अर्थः प्लीज नोट डाउन अनिशम इत्यस्य अर्थः निरन्तरं सदा सर्वदा इति भवति समीचीनम् अमर शंकर तनुः इत्यस्य अर्थः कः शब्दार्थः अमर यस सर हां व्हाट इज मीनिंग ऑफ तनुः तनुः तनु वेट्स मनु अमर शंक हैव यू सीन नो तनु वेट्स मनु सेकंड सीक्वल आल्सो हैज कम व्हाट इज मींस ऑफ तनु तनुवु निन्नदु पर्याय पदम किम तनुः इत्यस्य सो सिंपल मैन अभिमन्यु वदतु तनुः इत्यस्य अर्थः कः शरीरं वपुः गात्रं हां तनुः शरीरं वपुः गात्रं इति भवति अस्तु रोहित कुमार वक्रम इत्यस्य विलोम पदं किम् वक्रम इत्यस्य विलोम पदम् सी दीस वर्ड्स लुक वेरी सिंपल व्हेन इट कम्स वी गेट सो मच कंफ्यूज्ड वक्रम इत्यस्य विलोम पदं किम् वक्रम वक्रम इत्यस्य अर्विल कः वदति वक्रम इत्यस्य विलोम पदम आदर्श सरलम सरलम वक्रम सरलम अवक्रम इत्यपि भवन्तः लिखितुं शक्नुवन्ति अस्माभिः एकं नाटकं कृतम् आसीत् अष्टावक्रः डु यू रिमेम्बर् ऐ थिङ्क् वेन् यु आर् इन् सिक्स्त् इट् वास् देर् अष्टावक्रः ब्यूटिफुल् अग्रे चलामः कज्जलमलिनं धूमं मुञ्चति शतशकटीयानम् बाष्पयानमाला संधावति वितरन्ति ध्वानम् यानानां पंक्तयो ह्यनन्ताः कठिनं संस्मरणं शुचिपर्यावरणं शुचिपर्यावरणं कज्जलमलिनं धूमं मुञ्चति शतशकटीयानम् बाष्पयानमाला संधावति वितरन्ति ध्वानम् यानानां पंक्तयो ह्यनन्ताः कठिनं संस्मरणम् ओन्ली टू संधिस् आर् देर् ओके फर्स्ट निखिल् वाट् इस् द संधिच्छेद आफ् ह्यनन्ताः ह्यनन्ताः इति पदस्य संधिच्छेदं सम्पादयतु
study is speaking, but his voice is not coming. It's not coming? ह्यनन्ताः इत्यस्य सन्धिच्छेदः सर् अहं करोमि करोतु करोतु हि अधिकम् अनन्ताः हि अधिकम् अनन्ताः ह्यनन्ताः यण् सन्धिः समीचीनं ब्यूटिफुल् नेक्स्ट् आदर्शे पङ्क्तयो ह्यनन्ताः अत्र सन्धिच्छेदं करोतु पंक्तयो ह्यनन्ताः पंक्तयो प्लस ह्यनन्ताः सर ओ नास्ति पंक्तयो पंक्तयः अधिकं अनन्त्यः पंक्तयः अधिकं अनन्ताः उत्तम पंक्तयः अधिकं अनन्ताः पंक्तयो ह्यनन्ताः विसर्गसन्धिः विसर्गस्य ओत्वं प्राप्नोति समीचीनम् रवितेजः कज्जलमलिनं कथं विग्रहः समासविग्रहं वदतु कज्जलेन मलिनं एनीबडी एल्स् कज्जलमलिनं आदर्श करेक्ट् कज्जलम इव मलिनम कज्जलम इव मलिनम कर्मधारय समास मलिनम मीन्स डर्टी डर्टी लाइक द ब्लैक कज्जलम मीन्स व्हाट यू अप्लाई ऑन द आईज द गर्ल्स अप्लाई सो इट वाज सो डार्क दैट मीन्स द स्मोक इफ यू इन द सिटी नो इफ यू टेक आउट योर बॉडी इट कम्स लाइक काजल कज्जलम मीन्स काजल कज्जलम इव मलिनम कज्जल मलिनम आई होप आई हैव एक्सप्लेन्ड यू दिस व्हेन यू आर इन द स्कूल नेक्स्ट अभिमन्यु बाष्पयानमाला विग्रहवाक्यं वदतु बाष्पयानमाला Anybody else? Bhashpayanam mala. Bhashpayanam mala. Shuddham. Very good. Correct. Sir, what is Bhashpayanam, sir? Bhashpayanam namakim shabdarteshu pasyato. What is Bhashpayanam mala? Dhumam, sir. Atra asti pasyato. Asti va? Rose of train. Bhashpayanam. Bhashpam namakim. Earlier they used to use the coal, no? For the trains. So, Bhashpayananam mala, Bhashpayana mala, samichin. Sir, can you repeat once again for samasa, sir, Bhashpayana mala? Bhashpayananam mala, Bhashpayana mala. Deepavali hi asti kalu. दीपानाम आवलिहि दीपावलिहि पुष्पमाला पुष्पाणाम माला पुष्पमाला एवं हाँ आदर्श पंक्तयः इत्यस्य विशेषणं किमस्ति सर पंक्तयः इत्यस्य विशेषणं ह्यन्ताः सर आई एक्सपेक्टेड दिस Please refine your answer. Sir. Panktayaha ityase visheshanam kim? Anantaha, sir. It should be anantaha. Don't say hyanantaha. Okay? It is anantaha panktayaha. Good. Very nice. Sai Ishwar. Yes, sir. Atra... वितरन्ति इत्यत्र कः प्रत्ययः प्रत्यय वितरन्ति
with Vittaranti, we have discussed just now in the first stanza. Shall I tell, sir? I know you will tell. Vittaranti, Saishwar. Pullinge, Vittaran, Vittarantau, Vittarantaha, iti bhavati. Vittara adhikamam. स्त्रीलिंगे वितरन्ति वितरन्त्यौ वितरन्त्यः इति भवति नपुंसकलिंगे वितरत् वितरति वितरन्ति इति भवति कः प्रत्ययः वितरन्ति इत्यत्र कः प्रत्ययः अभिमन्यु वदति वा शत्रुप्रत्ययः अस्तु रवितज वितरन्ति इति इति पदस्य विशेष्यं किम् वितरन्ति इति पदस्य विशेष्यं किम् वितरन्ति इति विशेषणम् अस्ति तस्य विशेष्यपदं किम् आनम् नॉट ऑडिबल अभिमन्यु कैन यू आंसर ध्वनम नास्ति नास्ति अशुद्ध वाष्पयानमाला हां वाष्पम वाष्पयानमाला वितरन्ति वाष्पयानमाला इति समीचीनं तन्मय ध्वनम इति शब्दार्थः कः ध्वनम इत्यस्य शब्दार्थः कः डोंट सी द शब्दार्थस इन डाउन डू यू नो तन्मयः तस्मिन्मयः तन्मयः नास्ति श्रीतनः जानाति वा ध्वनम Dhvanam, very important, my dear boys. In the board exam, it will come. Ravah. Shabdaha, samichinam. Dhvani. Dhvanihi, shabdaha, dhvanam, iti bhavati. Okay, one more important question I will ask you. Who is ready? Shritan. Atras sandhavati iti kriyapadam asti. संधावती इति क्रियापदस्य कर्तृपदं किम् श्रीतन संधावती बालकः वेगेन धावति अत्र धावती इति क्रियापदस्य कर्तृपदं बालकः भवति अस्यां कवितायां संधावती इति क्रियापदस्य कर्तृपदं किम् द्वानम् ध्वानम् कर्तृपदं सर्वदा प्रथमा विभक्तौ भवति कः वदति बाष्पयानमाला धावति कथं धावति ध्वानं वितरन्ति बाष्पयानमाला धावति इति भवति अवगतम् एवं शुद्धम्